वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघुमञ्जूषायां सुबर्थवादे संप्रदानं तद्भेदाः पच्येशेते इति अंशान् पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति उद्देश्यत्वं चतुर्थ्यर्थः इत्युक्तम्। उद्देश्यत्वं नाम किम्? इच्छा विषयत्वं उद्देश्यत्वं इति प्राचीनानां यन्मतं वर्तते तन्मतस्य विचारः। द्वितीयः अंशः पितृभ्यः श्राद्धं दद्यात् इति प्रयोगः कथम् इति विचारः। तृतीयः अंशः दाधात्वर्थे मात्रग्रहणस्य प्रयोजनं किम्। ततः संप्रदानभेदाः के, तेषां उदाहरणानि कानि। अन्तिमः अंशः पच्येशेते तत्र संप्रदाने चतुर्थी विभक्तिः कथम् अर्थात् संप्रदानसंज्ञा कथम् इति विचारः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः संप्रदानत्वं चतुर्थ्यर्थः, संप्रदानं चतुर्थ्यर्थः, उद्देश्यत्वं चतुर्थ्यर्थः इति प्राचीनानां मतम्। उद्देश्यत्वं नाम किम्? इच्छा विषयत्वं इति अभिप्रयन्ति तन्मतनिरासः। उद्देश्यत्वं उद्देश्यादिपदशक्यतावच्छेदकतया सिद्धं पदार्थान्तरम् इति निरूपणम्। पितृभ्यः श्राद्धं दद्यात् इति प्रयोगः कथम् इति विचारः। क्वचित् प्रतिग्रहः परस्वत्वहेतुः, क्वचित् स्वस्वत्वनिवर्तकः, त्यागोऽपि परस्वत्वहेतुः। परमात्रस्वत्वोत्पत्तिः इत्युक्तम्। तत्र मात्रग्रहणस्य प्रयोजनं किम् इति विवरणम्। लाघवेन स्वत्वजनकत्यागस्यैव दाधात्वर्थत्वम् इति शब्दशक्तिप्रकाशकायां प्रतिपादितं वर्तते तन्मतविमर्शः विचारः। अनिराकरणात् कर्तुः त्यागाङ्गं कर्मणेप्सितं प्रेरणानुमतिभ्यां च लभते संप्रदानतां संप्रदानभेदाः। तत्र क्रियाग्रहणं कर्तव्यं पच्येशेते, तद्वार्तिकम् आवश्यकं वा न वा इति विचारः। कारकचतुर्थ्याः संप्रदानत्वशक्तिमान् अर्थः। संप्रदानत्वम् अर्थः इति नैयायिकानां मतम्। मञ्जूषाकारः किमभिप्रैति? संप्रदानत्वशक्तिमान् अर्थः। सा शक्तिः संप्रदानत्वशक्तिः तद्धात्वर्थसम्बन्धि कर्मनिष्ठ फलनिरूपकत्वेन इच्छाविषयः यः वर्तते तन्निष्ठा भवति संप्रदानत्वशक्तिः। उदाहरणं पश्यामः। विप्राय गां ददाति दानकर्म गौः, तन्निष्ठं फलं किं? स्वत्वं। तन्निरूपकत्वेन धातुः इच्छाविषयः कः? विप्रः। विप्रः गोनिष्ठदानजन्यस्वत्वनिरूपको भवतु इति धातुः इच्छा वर्तते। कर्मणा यमभिप्रैति स संप्रदानम् इति पाणिनेः सूत्रम्। उद्देश्यः चतुर्थ्यर्थः। उद्देश्यत्वं नाम किम्? इत्युक्तौ इच्छा विषयत्वम् उद्देश्यत्वम् भूषणसारादौ प्रतिपादितं वर्तते। उदाहरणम्। चैत्रो विप्राय गां ददाति, चैत्रः विप्राय गां ददाति। अत्र चैत्रीय इच्छा विषयत्वम् एवमेव दानोद्देश्यत्वम् उभयं कुत्र वर्तते? विप्रे। अतः इच्छा विषयत्वम् एव उद्देश्यत्वम् इति पर्यवस्यति। एवञ्च विप्राय गां ददाति
स्वस्वत्व निवृत्ति परस्वत्व आपादन उभयानुकूल व्यापार दाधातोः अर्थः तदेकदेशे स्वत्वे चतुर्थ्यर्थस्य नाम उद्देश्यत्वस्य कथम अन्वयः निरूपितत्व संबंधेन अन्वयः तर्हि कथम बोधः जायते विप्राभिन्न इच्छा विषय निरूपित स्वत्व निवृत्ति परस्वत्व आपादन उभयानुकूलः व्यापारः एवं रीत्या तत्र बोधः जायते इच्छा विषयत्वं उद्देश्यत्वं इच्छुक्तं प्राचीनानां मतं परन्तु मञ्जूषाकारः एतं मतं नाङ्गीकरोति कुतः एकं उदाहरणं दोष प्रदर्शनाय उच्यते देवो रूपवान् इति स्वीकुर्मः अत्र देवं उद्दिश्य किं विधीयते रूपवत्वं विधीयते एवञ्च देवे उद्देश्यत्वं प्रतीयते परन्तु इच्छा विषयत्वं प्रतीयते वा न प्रतीयते अतः इच्छा विषयत्वं उद्देश्यत्वं इति वक्तुं न शक्यते अतः उद्देश्यत्वं पदार्थान्तरं उद्देश्यादिपदशक्यतावच्छेदकतया सिद्धं पदार्थान्तरं इति मञ्जूषाकृत स्पष्टीकृतं संप्रदान विषये इच्छा विषयत्व समानाधिकरण एवं रीत्या तत्र चतुर्थ्यर्थः अङ्गीकार्यः इति मञ्जूषाकृत प्रतिपादितं वर्तते विप्राय गां ददाति अत्र संप्रदानं चतुर्थ्यर्थः धर्मस्य चतुर्थ्यर्थत्वं नैयायिकाः प्रतिपादयन्ति नाम संप्रदानत्वं परन्तु धर्मी संप्रदानं तत्र अभेदेन विप्रस्य अन्वयः भवति विप्राभिन्नं यत् संप्रदानं संप्रदानस्य स्वनिष्ठ उद्देश्यता निरूपकत्व संबंधेन कुत्र अन्वयः धात्वर्थ दाने अन्वयः एवञ्च विप्राभिन्नं यत् संप्रदानं तन्निष्ठ उद्देश्यता निरूपकं दानं इति तत्र बोधः जायते अथवा संप्रदान विप्रियं विप्रदान विप्र संप्रदानकम् इति वा तत्र बोधः इति मञ्जूषायां स्पष्टीकृतं वर्तते अत्र आक्षेपः क्रियते पितृभ्यः श्राद्धं दद्यात् स्वस्वत्व निवृत्तिपूर्वक परस्वत्व आपादनम् इत्युक्तं तर्हि अयं प्रयोगः कथं सिध्यते पितृभ्यः संप्रदानसंज्ञा कथम् इति आक्षेपः कुतः केन सूत्रेण संप्रदानसंज्ञा कर्मणा यमभिप्रैति स संप्रदानम् विप्राय गां ददाति तत्र समन्वयः भवति कुतः गोनिष्ठस्वत्वनिरूपकत्वं कुत्र वर्तते विप्रे वर्तते अतः तत्र चिन्ता नास्ति परन्तु पितृभ्यः श्राद्धं दद्यात् तत्र श्राद्धनिष्ठस्वत्वे पितृनिरूपितत्वं बाधितम् अतः पितृभ्यः कथं संप्रदानसंज्ञा इति शङ्का तस्य समाधानमुच्यते स्वस्वत्वनिवृत्तिपूर्वक परमात्रस्वत्व आपादनानुकूलः व्यापारः दाधात्वर्थः इत्युक्तम् परमात्र स्वत्वापत्तिः स्वत्वापादनम् ब्राह्मणाय गां ददाति गोनिष्ठ स्वत्वं निवर्तते तत्र धातुः ब्राह्मणस्य स्वत्वं उत्पद्यते एवञ्च अयं मुख्यः प्रयोगः परन्तु पितृभ्यः श्राद्धं दद्यात् अत्र पितृभिः प्रतिग्रहः कुत्र वर्तते नास्ति अतः श्राद्धे पितृनिरूपितं स्वत्वं नैव उपजायते अतः अत्र दाधात्वर्थः परस्वत्व उत्पादनं किल बाधितः एवञ्च स्वस्वत्वनिवृत्तिपूर्वक परमात्रस्वत्वापत्तिः तदनुकूलत्याग एव प्रकृते दाधातोः अर्थः प्रकृते
पितृभ्यः श्राद्धं दद्यात्। पितॄणां श्राद्धे दाधात्वर्धत्यागोद्देश्यत्वं वर्तते, अतः संप्रदानत्वं। एवञ्च पितृभिन्न संप्रदाननिष्ठा या उद्देश्यता तन्निरूपकः स्वस्वत्वनिवृत्त्यनुकूलः व्यापारः, एवं बोधः जायते। अत्र शंका क्रियते स्वस्वत्वनिवर्तकोऽपि त्यागः न परस्वत्व हेतुः, अतः प्रतिग्रह मात्रेणैव प्रतिग्रहादेरेव परस्वत्व हेतुत्वात् स्वस्वत्वनिवर्तकोऽपि त्यागः परस्वत्व हेतुः न भवति किल इति शंका कृता। तस्याः शंकायाः समाधानमुच्यते। कथं शंका कृता? स्वस्वत्वनिवर्तकोऽपि त्यागः न परस्वत्व हेतुः, कुतः प्रतिग्रहमात्रेणैव परस्वत्वं ज्ञायते, अतः त्यागमात्रेण तत्र परस्वत्वं नैव जायते किल इति शंका। तस्याः समाधानम् उच्यते, त्यागः अपि परस्वत्व हेतुः, अत एव किमुच्यते ब्राह्मणाय त्यक्तायां गवि गौरियं ब्राह्मणस्य न मम इति प्रतीतिः इति व्यवहारः जायते वा न वा? जायते, अतः त्यागोऽपि परस्वत्व हेतुः। क्वचित् प्रतिग्रहः परस्वत्व हेतुः, क्वचित् स्वस्वत्वनिवर्तकः त्यागः परस्वत्व हेतुः। काशीं गतः कश्चित् किं करोति? कश्चन दाता वर्तते, काशीं प्रति गतवान्, सः तत्र स्वग्रामस्थितं कञ्चित् पुरुषमुद्दिश्य कथं संकल्पं करोति? अस्मै धनं दास्यामि, तस्मै इदं न मम इति तत्र धनं त्यक्तवान् अर्थात् संकल्पेन। तत्र पात्रभूतः पुरुषः कुत्र वर्तते? अन्यस्मिन् ग्रामे वर्तते। सः तादृशधनग्रहणात् पूर्वं मृतः, तथापि तत्पुत्रादयः वर्तन्ते, धातुः इदानीं धनं न भवति, धातृसम्बन्धि न भवति, मृतसम्बन्धि तद्धनं भवति, अतः तत्पुत्रादयः पितृदायत्वेन काश्यां त्यक्तं यद्धनं वर्तते तद्धनं ते एव गृह्णन्ति, अन्ये नैव गृह्णन्ति इति लोकव्यवहारः। अतः अत एव पात्रविशेषाय ददाति, अतः त्यागोऽपि तत्र किं भवति? परस्मत्व हेतुः भवति। अत एव किमुच्यते मनसा संकल्पमात्रेण पात्रमुद्दिश्य जलमध्ये जलं क्षिपेत् इति मनुवचनम्। तर्हि शंका क्रियते प्रतिग्रहः व्यर्थः किल इति चेत् तत्र समाधानमुच्यते प्रतिग्रहः फलातिशयजनकः। फलातिशयः धातुः लब्धौ अष्टगुणं पुण्यं, लब्धावष्टगुणं पुण्यम् इति दात्रा दत्तं धनम् उद्दिष्टः पुरुषः प्रतिगृह्णाति चेत् तर्हि धातुः अष्टगुणं पुण्यं भवति। परलोके पुण्यलाभाय दत्तस्य द्रव्यस्य स्वीकारः प्रतिग्रहः, अयं भेदः। परितोषादिना दत्तवस्तुन स्वीकारः तथा नास्ति, तेन परितोषात् दत्तानां तिलादीनां स्वीकारेऽपि तत्र प्रत्यवायः न भवति। संकल्पेन यदि दीयते तदानीं तिलस्वीकारे तत्र दोषः, तत्र प्रीत्या यदि दीयते तदानीं तत्र दोषः नास्ति। एवञ्च इदानीं किमागतं? स्वस्वत्वनिवृत्तिपूर्वकपरमात्र
परस्मत्वोत्पत्यनुकूल व्यापार त्याग इत्युक्तम्। परस्मात्रस्वत्व तत्र मात्रग्रहणस्य प्रयोजनं किम्, किमर्थं मात्रग्रहणम् इति विचारः क्रियते। तत्र अत्र विशेषः उच्यते, पित्रादिभिः धर्मशास्त्रानुसारेण पुत्रेभ्यः धनं विभज्यते, परन्तु एते दशपुत्राः सन्ति, दशानां कृते धनं क्षेत्रादिकं वा विभक्तं वर्तते, परन्तु एते प्रेमातिशयेन किं कुर्वन्ति, तत्र पुनः तत्सर्वं मिश्रीकुर्वन्ति, अनन्तरं भवतु विभागः इति। तदानीं मिश्रीकृतं यद् द्रव्यं वर्तते तस्य द्रव्यस्य संसृष्टम् इति नाम, संसृष्टः नाम संसृष्टमस्यास्ति इति संसृष्टः। स च न यः कश्चित् असंसृष्टः, एवञ्च संसृष्टः नाम पितृपितृव्यपुत्राः इति तत्र व्यवहारः। इदानीं को वा विशेषः? एवञ्च प्रकृते अनुजादेः स्वत्वोत्पत्त्या ददाति इति प्रयोगापत्तिः इति शंका। पुनः मिश्रीकृतधन अनुजादिकं प्रति संसृष्टं यत् वर्तते तत् ददाति इति प्रयोगापत्तिः। तद्वा तत्र पूर्वमेव स्वस्वत्वं निष्पन्नम्, इदानीं तथा नास्ति, अत एव किमुच्यते परमात्रस्वत्व इति मात्रपदं तत्र गृहीतम्, दाधात्वर्थरक्षणे मात्रपदम्। प्रकृते परस्वैव स्वत्वं नोत्पद्यते किन्तु स्वस्यापि स्वत्वम्, एवञ्च तत्र ददाति इति प्रयोगः नास्ति। अत्र आक्षेपः क्रियते, उपेक्षायामपि ददाति इति प्रयोगः भवति, उपेक्षा इति चेत् उपेक्षा नाम ताटस्येन स्थितिः, परन्तु तत्र तथा प्रयोगः नास्ति। कुतः? उपेक्षा नियमतः परस्मत्वोत्पादिका न भवति, अतः उपेक्षायां ददाति इति प्रयोगः नास्ति। अत्र कश्चन विशेषः उच्यते, शब्दशक्तिप्रकाशिकायां जगदीशतर्कालङ्कारैः किञ्चित् मैथिलैः उक्तं मतं प्रस्तूय तत् निरस्तं वर्तते, यत्तु इत्यादिना। तत्र तैः किमुक्तम् इत्युक्तौ मैथिलैः, स्वीकारजन्यस्य स्वत्वस्य जनकः त्यागः दानम्। स्वीकारः नाम अदृष्टार्थत्यक्तद्रव्यग्रहणं स्वीकारः, अदृष्टजनकीभूतत्यागविषयधर्मिक स्वस्वत्वप्रकारकज्ञानम् इत्यर्थः स्वीकारः। एवञ्च तज्जन्यस्वत्वजनकत्वे सति स्वत्वध्वंसजनक इच्छा दानम् इति तस्य अर्थः। एवञ्च दासाय भक्ष्यं ददाति, तत्र ददाति हि मुख्यः न भवति। कुतः? तत्र भक्ष्यादेः अदृष्टप्रयोजकत्वं नास्ति, नाम अदृष्टप्रयोजकत्यागविषयत्वं नास्ति, अदृष्टजनकत्वं नास्ति। मनसा पात्रमुद्दिश्य धनत्यागस्तु न दानत्वेन व्यवह्रियते, मैथिलैः उक्तम्। मनसा पात्रमुद्दिश्य धनत्यागः वर्तते, तत्र दानत्वेन व्यवहारः नास्ति इति, तत् उत्सर्गमात्रं त्यागमात्रम् इति। तत्र प्रतिग्रहजन्यस्वत्वं प्रति हेतुभूतवैधत्यागस्यैव दानत्वेन व्यवहारः। उपेक्षा नाम स्वत्वध्वंसजनकः त्यागः, स्वत्वजनकत्वस्य
तत्र अन्तर्भावः नास्ति इति मैथिलैः मुक्तं वर्तते। तत्तु नयुक्तमिति शब्दशक्तिप्रकाशिकाया निरस्तं। कथं निरस्तं? लाघवेन स्वत्वजनक त्यागस्यैव दाधात्वर्थत्वं। कुतः? तिलां अस्मै प्रतियच्छति, तुरगम् अस्मै विक्रीणीते। तत्र द्रव्यान्तरग्रहणपूर्वकं दानमेव प्रतिदानम्, मूल्यग्रहणपूर्वकं दानमेव विक्रयः। अयं भेदः। तत्रापि मुख्यमेव संप्रदानत्वं चतुर्ध्या बोध्यते इति तर्कालङ्कारैः उक्तम्। मञ्जूषाकारः तन्मतं निरस्यते। विक्रयोऽपि स्वत्वजनकः न भवति, मूल्यदानपूर्वकस्वीकाररूप क्रयस्यैव स्वत्वजनकत्वम्। क्रयस्यैव इत्युक्तम्, क्रयस्यैव इत्युक्तो विक्रयस्य व्यवच्छेदः। अतः तत्र ददातिप्रयोगः कर्तुं नैव शक्यते, नैव कर्तव्यः। यदि प्रयुज्यते अयं मुख्यः प्रयोगः न भवति, किन्तु गौणः। स्वत्वं दानादिनाश्यं प्रतिग्रहादिजन्यम्, अतिरिक्तपदार्थरूपं भवति। दातृविषये दानादिनाश्यं स्वत्वं, प्रतिग्रहीतृविषये प्रतिग्रहादिजन्यं। तत् बहिरिन्द्रियवेद्यं भवति। स्वं पश्यामि इति व्यवहारः वर्तते। स्वत्वसाक्षात्कारे च दातृसम्बन्धि स्वत्वव्याप्य प्रतिग्रहीतृसम्बन्धि यथेष्ट विनियोज्यत्ववमिदम् इति ज्ञानं तत्र हेतुः भवति। कुत्र? स्वत्वसाक्षात्कारे इदं ज्ञानं हेतुः। सम्प्रदानभेदाः उच्यन्ते। वाक्यपदीये किमुक्तम्? अनिराकरणात् कर्तुः त्यागाङ्गं कर्मणेप्सितं प्रेरणानुमतिभ्यां च लभते सम्प्रदानताम्। सम्प्रदानं त्रिविधम्। सम्प्रदानं वाक्यपदीयकृता सम्प्रदानशब्दस्य अन्वर्थत्वं स्वीकृतं वर्तते। अतः त्यागाङ्गम् इति लभ्यते अन्वर्थत्व। दीयमानस्य स्वत्वनिवृत्तिः परस्वत्व आपादनम्, अयमेव त्यागः। तत्र अङ्गं निमित्तम् इति तस्य अर्थः। एवञ्च त्यागाङ्गं कर्मणा ईप्सितं कर्तुः अनिराकरणात् तदेकम्, कर्तुः प्रेरणया, कर्तुः अनुमतेश्च, हेतुत्रयं वर्तते। अनिराकरणं, प्रेरणा, अनुमतिः, त्रिभिः सम्प्रदानव्यपदेशं लभते। कर्मणा ईप्सितं यत् वर्तते त्यागाङ्गं यद्वर्तते, तत् त्रिभिः हेतुभिः सम्प्रदानसंज्ञां लभते। त्यागाङ्गं नाम त्यज्यमानं यत् कर्म गवादि, कर्तुः कर्मणा, कर्मणां क्रिया, क्रियया ईप्सितं यद्वर्तते, तत् अनिराकरणात् प्रेरण अनुमतिभ्यां च सम्प्रदानत्वं भजते। अर्थात् अनिराकर्तृ, प्रेरयितृ, अनुमन्तृ, सम्प्रदानं त्रिविधम्। उपाध्यायाय गां ददाति, त्यज्यमानं गवादि यद्वर्तते तत् उपाध्यायेन सम्बध्यते। तदभिप्रायेण किल त्यागः? स च उपाध्यायः अभिसम्बध्यमानं गवादिकं मास्तु इति न निराकरोति। यदि निराकुर्यात् तर्हि त्याग एव न भवति। त्यागः नाम परस्वत्वापत्तिपर्यन्तः अनुमन्यते दीयमानम् उपाध्यायः। अतः अनुमतिरेव उपाध्यायनिष्ठः कारकत्वसम्पादकः व्यापारः। तेन उपाध्यायस्य कारकत्वात् सम्प्रदानत्वम्। प्रकृते अनुमन्ता उपाध्यायः। सूर्याय अर्घ्यं ददाति, अत्र सूर्यः नैव प्रार्थयते, न अनुमन्यते अथवा न निराकरोति। अत्र देवतायाम् अनिराकरणमेव व्यापारः।
कदाचित् प्रेरणा मह्यं गां देहि तत्र प्रेरणा वर्तते एवं रीत्या त्रिविधं संप्रदानम् भाष्यरीत्या संप्रदान शब्दस्य अन्वर्थत्वं नास्ति अतएव पत्येशेते इति सूत्रेणैव संप्रदान संज्ञा सिद्ध्यते क्रियाग्रहणं न कर्तव्यम् इति क्रियाग्रहणं कर्तव्यम् इति वार्तिकं प्रत्याख्यातं वर्तते कुतः एकं उदाहरणं भाष्यस्थं खंडिकोपाध्यायः शिष्याय चपेटां ददाति तत्र ददातेः प्रयोगः तत्र मुख्यार्थापेक्षया संप्रदान संज्ञा नास्ति कुतः संयोग विशेषानुकूलः व्यापारः ददात्यर्थः एवं खंडिकोपाध्याय शिष्याय चपेटां ददाति एवं रीत्या व्यापारः प्रसृतकरतलम् अत्र खंडिकोपाध्यायः नाम युवा बालाध्यापकः अथवा अथर्ववेदीय ग्रंथभाग अध्यापकः प्रकृते ददाति मुख्यः न भवति तथापि अत्र संप्रदान संज्ञा सिद्ध्यति रजकाय वस्त्रं ददाति तत्र वस्त्राणां निर्णेजनाय कञ्चित् कालं रजकाधीनीकरणं करोति ददात्यर्थः तत्र शेषत्व विवक्षायां रजकस्य वस्त्रं ददाति इति तत्र षष्ठी विभक्तिः संप्रदानं अन्वर्थं भवति इति ये वदन्ति तेषां मते रजकाय वस्त्रं ददाति इति प्रयोगः कथं प्रयोगः नोपपद्येत अजां ग्रामं नयति ग्रामः अजा संबद्धो भवतु इति नेतुः इच्छा नास्ति कीदृशी इच्छा वर्तते अजा ग्राम संबद्धा भवतु यदा ग्रामः अजा संबद्धो भवतु इति इच्छा वर्तते तदानीं भवतु ग्रामस्य संप्रदान संज्ञा भवति अजां ग्रामं नयति इति तत्र अजापुरीश संयोगेन अधिक सस्य संपत्या विलक्षण शोभा जननाय ग्रामं अजा संयुक्तं करोति इत्याशंकां भूषणसारे इष्टापत्य इष्टापत्तिरेव इति समाहितवन्तः भूषणकारादयः मञ्जूषाकारः तन्मतं निरस्यति कुतः अजां ग्रामं नयति तत्र परया कर्मसंज्ञया संप्रदान संज्ञायाः बाधः वर्तते अतः दोषः नास्ति अन्यथा ग्रामसम्बद्धा भवतु इत्यभिप्रायेण अजानयने अजायाः संप्रदानत्वापत्तिः अतः परया कर्मसंज्ञा इति वारणमेव अत्र उचितम् पत्येशेते अकर्मकधातुस्थले कर्म नैव वर्तते तत्र कर्मणा इमभिप्रैति इति संप्रदानसंज्ञा कथम् इति शंकायां क्रियया इमभिप्रैति क्रियाग्रहणं कर्तव्यम् इति वार्तिकम् आरब्धम् तत्र कात्यायनेन कुतः श्राद्धाय निग्रहते युद्धाय सन्नह्यते पत्यायशेते एतादृशानि उदाहरणानि पत्येशेते उपसर्पणपूर्वकशयने शीं अत्र वर्तते पतिम् उपसृत्य शेते कर्मणा विप्रैति कर्मणा इति परिच्छेद्य क्रियया इति वक्तव्यम् एवञ्च अकर्मकक्रियोद्देश्यस्य संप्रदानत्वार्थं श्राद्धाय निगर्हते युद्धाय सन्नह्यते सर्वत्र संप्रदानसंज्ञा सिद्ध्यति क्रियाग्रहणं कर्तव्यम् इति वार्तिकं प्रत्याख्यातं भाष्ये कथं प्रत्याख्यातं तत्तरिहि वक्तव्यं न वक्तव्यं कथं क्रियां हि नाम लोके कर्मेच्युपचरन्ति कां क्रियां करिष्यसि किं कर्म करिष्यसि कर्म पदेन क्रिया उच्यते एवमपि कर्तव्यं कृत्रिमाकृत्रिमयोः कृत्रिमे सम्प्रत्ययः
इति शंकायां पुनः उक्तं क्रियापि कृत्रिमं कर्म इत्युक्तं। अतः कर्तुरीप्सिततमं कर्म तेनैव सिध्यति कर्म संज्ञा वर्तते क्रियाया अपि। अतः क्रियया क्रियापि क्रियया ईप्सिततमा भवति। क्रियापि क्रियया ईप्सिततमा कया क्रियया पुनः शंका। संदर्शन क्रियया प्रार्थयति क्रियया अध्यवस्यति क्रियया इति तत्र भाष्ये समाहितं वर्तते। एवञ्च क्रियापि कृत्रिमं कर्म। अस्य भाष्यस्य अयमर्थः क्रिया अपि कर्मशब्देन लोके व्यवह्यते। काम क्रियां करिष्यसि एवमेव तस्मिन्नर्थे किं कर्म इति। एवञ्च बहुलक्ष्य संस्कारानुरोधेन कर्मशब्देन कर्म कर्तुरीच्छितं कर्म एवमेव क्रिया उभयमपि। कृत्रिमाकृत्रिमयोः इति न्यायः वर्तते। कृत्रिमस्यैव ग्रहणं किल अकृत्रिमस्य कथम् इत्युक्तौ तत्र उक्तं क्रियापि कृत्रिमं कर्म कर्तुरीप्सिततमं कर्म कर्तुः क्रियया आप्तम् इष्टतमं कारकं कर्मसंज्ञं भवति। कृत्रिमस्यैव ग्रहणं न तु कर्मशब्देन अकृत्रिमस्य क्रियारूपस्य किल इत्युक्तौ क्रियापि कृत्रिमं कर्म इत्युक्तम्। पुनः शंका कृता कृत्रिमकर्मत्वं क्रियायाः कथं सिध्यति इत्युक्तौ कर्तुरीप्सिततमं कर्म इत्युक्तं किल इत्युक्तौ तस्य समाधानं किमुक्तं क्रियापि क्रियया ईप्सिततमं द्रव्यमेव कर्म इति नियमः नास्ति क्रियापि कर्म भवति। पश्य मृगो धावति तत्र पश्य किं पश्य मृगं पश्य इति न धावनं पश्य मृगकर्तृकं धावनं पश्य अत्र क्रियायाः कर्मत्वं। भोक्तुमिच्छति क्रियोः उभयोरपि पश्य मृगो धावति अत्र पश्य धावति उभयोरपि साध्यत्वं। भोक्तुमिच्छति भोजनमिच्छति भोक्तुम् अव्ययत्वम् इच्छति तत्र भोजनं कृत्वं ल्युडन्तः भवति। असत्त्वभूतः धात्वर्थः पच्येषेते तत्र अन्या क्रिया नैव प्रयुक्ता किल कया क्रियया शयनक्रियायाः कर्मसंज्ञा इत्युक्तौ प्रार्थयति क्रियया अध्यवसिति क्रियया वा इति। तस्यैव विवरणं भाष्ये किमुक्तं ययेष मनुष्यः प्रेक्षापूर्वकारी भवति इति। प्रेक्षापूर्वकारी नाम विचारपूर्वं क्रियाकर्ता यः मनुष्यः सः बुद्ध्या नाम बुद्धिवृत्त्या प्रथमं कञ्चिदर्थं फलरूपं पश्यति इति तस्य भाष्यस्य अर्थः। एवञ्च प्रथमतः फलविषयकसङ्कल्पः जायते तदेव दर्शनं। तेन अभिलाषः नाम फलोपायविषयः अभिलाषः प्रार्थना। तेन जायते अध्यवसायः। तेन मानसी प्रवृत्तिः या वर्तते स एव आरम्भः। आरम्भे क्रिया निर्वृत्तिः ततः फलावृत्तिः फल अवाप्तिः। भाष्ये सप्तमीभिः तृतीयाभिश्च पूर्वपूर्वस्य उत्तरोत्तरकारणता उक्ता वर्तते। एवञ्च क्रियापि क्रियया ईप्सिततमा भवति सापि कृत्रिमं कर्म इति फलितम्।